नीलग्रीवाय सहस्राक्षाय मीडुषे देव्यो नमः नमस्ते स्वायुधायानादाय कृष्णवे द्वाभ्यां नमो बाहुभ्यां तन्मने परिवेदन्मनो येति अस्मानुनश्च विश्वतः अथयतिस्वारे अस्मिन्निधेहितम् ओम नमस्ते सर्वभगवान् विश्वेश्वराय महादेवाय त्र्यंबकाय दुर्गान्तकाय त्रिकार्तिकाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः जपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमतेनां पतये नमो नमो व्याजनेनां पतये नमो नमो हरिकेशाय उपवीतने पुष्टानां पतये नमो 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 रुद्राय क्षेत्राणां पतये नमो नमः सूर्याय यमुनानां पतये नमो नमः रोहिताय स्तवये वृक्षाणां पतये नमो नमो रुद्रेवाय पतये नमो नमो भूतये सुधाय औषधीनां पतये नमो नमः चेर्घोषाय कन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्वनां पतये नमः सहमाय व्याजनाभ्यधिनीनां पतये नमो नमः कर्वाय शङ्गणे स्तेनानां पतये नमो नमः शङ्गणेश्वराणां पतये नमो नमः वञ्चते परिवञ्चते सायुनां पतये नमो नमः नितेनवे परिचरायारण्यानां पतये नमो नमः श्रुताभिभ्यादिकागुंसद्योष्णतां पतये नमो नमः किनद्यो नक्तगर्गनां पतये नमो नमः उष्णीशने ग्रजराज परिचानां पतये नमो नमः विश्वोदन्वाभ्यश्च वो नमो नमः आत्मानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आयुष्यभ्योऽभ्यश्च वो नमो नमः सर्वविद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः सपद्भ्योजान्नभ्यश्च वो नमो नमः श्रिष्ठभ्योजावद्भ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमः स्वेभ्योऽश्वपतिभ्यश्च वो नमः नमाभ्याजनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः गणाभ्यश्च गणपतिभ्यश्च वो नमो नमः वृत्सेभ्यो कृष्णपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यश्च वो नमो नमः ऋषभ्यो ऋषभेभ्यश्च वो नमो नमः ऋषेभ्यो ऋषभेभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतुभ्यश्च वो नमो नमः क्षत्रभ्यो रथारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जितेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो जन्मकृभ्यश्च वो नमो नमः प्रवेभ्यः स्वनेभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः भवाय च रुद्राय च नमः सर्वाय च प्रचोदये नमो नीलग्रीवाय सुशिखराय नमः कपटने सुजप्तकेशाय नमः सहस्राक्षाय नमो गृहाय विष्टाय नमो मेढष्टमाय च श्रमणे नमो रस्वाय नमो मनाय नमो बृहदे वर्षीयसे नमो वृद्धाय समृद्धने च अग्र्याय च प्रथमाय नमः आश्रये च जराय नमः शीघ्रियाय शीघ्राय नमः ऊर्ध्याय च स्त्रियाय नमः स्रोतस्याय च दीप्त्याय च नमो आजेष्टाय कृष्णाय नमः पूर्वजाय च प्रजाय नमः मध्यमाय च वृद्धाय नमो गण्याय च पुत्र्याय नमः सौभ्याय च धत्याय नमः याम्याय च क्षेम्याय च वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमः वन्याय च निश्याय च नमः श्रवाय च पुष्टिसाय च आशुसेनाय च वृद्धाय नमः सुराय च वृन्दवे नमः ब्रह्मणे च वर्धने च नमः विष्णवे च वने नमः सुदाय च पुत्र्याय च अन्याय च नमः विष्णवे च प्रभुजाय च नमः देवताय च प्रेहिताय च नमः शङ्करे च नमोदे नमः स्वाय धर्म सुधन्वये नमः विद्याय च भद्राय नमः कार्याय च नीत्याय नमः सूर्याय च रस्याय च नमः राज्याय च वैशन्त्याय च नमः कूप्याय च वृक्षाय च नमः
वर्ष्याय नमो वर्ष्याय नमो मेघ्याय विद्याय नमो यज्ञाय नमो वाक्याय रेष्म्याय नमो वास्तवाय वास्तवाय च ओम नमः सोमाय रुद्राय नमः कामराय दारुणाय नमः सिंहाय पशुपतये नमो रुद्राय दिवाय नमस्काराय नमः शंभवे समयोभवे नमः शंकराय नमस्काराय नमः शिवाय शिवधराय नमस्तीर्याय गुरुयाय नमः भाग्याय नमः भाग्याय नमः प्रदनाय नोतराय नमः भाग्याय नमः भाग्याय नमः शिष्टाय वेण्याय नमः शिष्टाय भाग्याय नमः प्रवृत्याय नमः किगुणाय किगुणाय बंधने च बलते नमः गोष्ठ्याय दिशाय नमः सव्याय देशाय नमः कार्याय नमः रेष्टाय नमः हृदयाय श्रेष्ठाय नमः पादं सव्याय रेष्टाय नमः शिष्याय हृत्याय नमः लोक्याय नमः रत्याय नमः पूर्ण्याय च सूर्याय नमः पण्याय नमः हिरण्याय नमः भगवानाय नमः विघ्नये नमः विघ्नये च प्रख्यते नमः वक्रेभ्यो देवानादेभ्यो नमः क्षीणकेभ्यो नमः विष्णुभ्यो नमः हरिकेभ्यो नमः अमिमक्केभ्यः ेन्द्रमेलोहिता येषां पुरुषाणां येषां सुनामादेवारोमोजेशाकिन्तनामोदोयादेर्द्रशिवातनो शिवा विश्वाहवे सुधे शिवारुद्रस्य वेशरीत्यानोमृदेवते क्षेत्रीराज प्रभरामहे मगं ध्यानसंदेवस्यं पुष्पं ग्रामे स्नावरणं ऋणानोदरमत्रिक्षयद्वीराय नमसाविधेमते यस्कन्धयो तमराय देवता तदस्यं दवृद्रमणेतो मारा महान्तमानात्मकं नानं सुगं मारा वैपितरमोदमातरं यामा सर्वा मानस्तोदे कमयमान आयुष्यमान भगोषमान अश्वेश्वरीर्षः वीरान्मानो रुद्रभामितोदि रविष्मन्तो नमसाविधेमते आरात्ते ओमप्रभुर शक्ष्मेत्वयत्तीराय सुरमस्मेते अस्तो रक्षाच नरुदिगासं भवतुग्रहः श्रीकङ्कत्रिवान्मर्गणभिमोहत्यमुग्रम् अन्यते अस्मिन्भवन्तु सेनाः पुरणरद्रसेनवदरकार्योः समीत्वस्तोकाय गणयाय गुणयाय वेष्टमसगणः श्रोणस्समना भवा प्रवेक्षाय चतुर्वेगं दिष्टमे तावेगं दिष्टमे द्वात्रेगं दिष्टमे चतुर्वेगं दिष्टमे चत्वारेगं दिष्टमे चतुष्चत्वारेगं दिष्टमे तादृक्वारेगं दिष्टमे वादश्च प्रसवश्च जगदुचतुर्भुजमोधानविष्टेभ्याञ्जायश्चाञ्जश्च भुवनश्चाधिपतिश्च विरादेवो महर्यज्ञने पुनस्मनिर्धामदानि सर्वे देवासोक्ताद पृथिव्या धर्मामाहिकं शेरमधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमते प्रत्यक्षं ब्रह्म वदिष्यामि सत्यं वदिष्यामि तद्भक्तारमवतु अवतु वक्तारम् ॐ शान्तिः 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 भद्रं श्रेयामदेवा भद्रं नश्येमाक्षभिर्यजत्राः स्वस्तवागं जस्वनाभिः यसेव देवहितं विदायुः चन्द्रोत्रस्रवः पूषा विश्ववेदाः सप्तनस्ताक्षरिष्ठनेमिः बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः